अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संसदि अद्य महत्वपूर्णेषु विधेयकेषु चर्चा। भाजपा कांग्रेस दलाभ्यां निज सांसदाः संसदि उपस्थातुं सञ्चेतिताः। चर्चां विनैव वित्तविधेयकस्य अभ्युपगमनार्थं प्रशासनस्य प्रयासः। नागपुर हिंसायाः मुख्यारोपिणः फहीम खानस्य आरक्षिनिग्रहणस्य अद्य अन्तिमं दिनं। न्यायालये तदीयः उपस्थापनम्। नागपुरस्य कतिपयस्थलेभ्यः तावत् सञ्चाररोधसञ्चेतना अपसारितं गता। बेंगलुरु नगरे अद्य प्रभृति आरभ्य 23 दिनाङ्कं यावत् राष्ट्रिय स्वयंसेवक संघस्य प्रतिनिधिसभायाः मन्त्रणा। सरसंघचालकस्य डॉक्टर मोहन भागवतस्य भवेत् सम्बोधनम्। अनेके महत्वपूर्णाः प्रस्तावाः पारिताः भविष्यन्ति। विदेशवार्तायां संयुक्तराज्यामेरिकादेशे इलॉन मस्क इत्येतस्मै विभागीयः निर्देशः। न्यायालयेन विवरणादिकं प्रसारयितुं कृतः अवरोधः। न्यायालयेन कथितम् अन्वीक्षणक्रमे लोकानां गोपनीयसूचना प्रचारः कथमपि न स्वीकार्यः। अन्ते तावत् संयुक्तराज्यामेरिकादेशे पिहितः भवेत् संघीयः शिक्षा विभागः। राष्ट्रपति डोनाल्ड ट्रम्प इत्येषः कार्यकार्यादेशे कृतवान् हस्ताक्षरम्। यूक्रेन देशेन सह खनिज सहमतौ अपि शीघ्रमेव हस्ताक्षरं करिष्यति असौ। इदानीं वार्ताः विस्तरेण। संसदि प्रवर्तमाने अर्थसंकल्पसत्रे विभिन्न मन्त्रालयैः सम्बद्धेषु अर्थसंकल्पप्रावधानेषु चर्चा प्रवर्तते। एतस्मिन्नेव क्रमे अद्य लोकसभायां प्रश्नकालः अथ शून्यकालः समाचरितः स्यात्। एतदतिरिच्य लोकसभायां जलशक्तिमन्त्रालयेन उपभोक्तृप्रकरणेन खाद्य सार्वजनिक वितरण मन्त्रालय कृषककल्याणमन्त्रालयैः सम्बद्धा अपि चर्चा आयोजिता स्यात्। तत्रैव लोकसभायां केन्द्रीयार्थसंकल्पसम्बद्धे लम्बितानुदानाभियानानि सदने मतदानार्थं प्रस्तुतानि भवेयुः। अथ विनियोगविधेयकत्रयम् अधिकृत्य अपि चर्चा समाचरिता स्यात्। अपरत्र राज्यसभायां प्रवर्तमानं शून्यकालं प्रश्नकालं च अतिरिच्य सांसदैः गृहमन्त्रालयेन सम्बद्धाः चर्चाः समाचरेयुः। सममेव राज्यसभायां बैंक विधि संशोधन विधेयकं समेत्य अनेकेषु वैयक्तिकविधेयकेषु अपि चर्चा करिष्यते। नागपुर हिंसायाः मुख्यारोपिणः फहीम खानस्य आरक्षिनिग्रहणस्य अद्य अन्तिमं दिनम् अस्ति। तावत् आरक्षिणः फहीम खानम् अद्य न्यायालयसमक्षम् उपस्थापयेयुः। अवधेयं यत् फहीम खान इत्यमुं विरुध्य हिंसाचारे संलिप्तानां समायोजनस्य आरोपः अस्ति। एतस्मिन् प्रकरणे साम्प्रतं यावत् आरक्षिभिः 84 जनाः निगृहीताः सन्ति। तत्रैव नागपुरे स्थितिः नियन्त्रिता अस्ति इति ध्यात्वा प्रशासनेन नगरस्य कतिपयस्थलेभ्यः सञ्चाररोधसञ्चेतना अपसारिता अस्ति। राष्ट्रपतिभवने स्थिते अमृतोद्याने आयोज्यमाने उद्यमोत्सवे ह्यः राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या सहभागं कृतवती। राष्ट्रपतिवर्या तत्र सूक्ष्म लघु मध्यमोद्योगानां विभिन्नानां प्रदर्शनापणानां निरीक्षणं कृतवती। येषु विश्वकर्मा उद्यमी केन्द्रं, महिलोद्यमी केन्द्रं, हरितोर्जा प्रविधि केन्द्रं च प्रमुखानि आसन्। राष्ट्रपतिवर्या चन्द्रयानस्य प्रारूपम् अपि तत्र अवलोकितवती। तत्रैव विश्वकर्म समाजम् आलक्ष्य सांस्कृतिकस्य कार्यक्रमविषयस्य विशेषस्य अपि आयोजनं कृतम् आसीत्। सूक्ष्मलघु मध्यमोद्यम मन्त्रालयः मार्च मासस्य 20 दिनाङ्कतः 30 दिनाङ्कं यावत् राष्ट्रपतिभवने उद्यमोत्सवम् आयोजयति। समग्रदेशस्य सूक्ष्मलघु मध्यमोद्यमिनां भावनाभिः सम्बद्धः अयं विशिष्टः उत्सवः अस्ति। सूक्ष्मलघु मध्यमोद्यमानां शक्तीकरणम् अथ तेभ्यः प्रोत्साहनप्रदानम् अस्य आयोजनस्य लक्ष्यमस्ति, येन देशस्य जीवद्रिक्थं विकसितं भूत्वा नागरिकाणां समक्षं समीपं च आगच्छेत्।
देशतः नक्सलवादस्य उन्मूलनक्रमे सुरक्षाबलैः ह्यः बृहत् साफल्यम् अवाप्तम्। छत्तीसगढ़-राज्यस्य बीजापुर-जनपदे द्वयोः स्थानयोः जातयोः संघर्षयोः प्रायः 35 नक्सलवादिनः मारिताः। विगतेषु कतिपयदिनेषु नक्सलवादिनः आलक्ष्य अन्वीक्षणरतानि सुरक्षाबलानि सफलतां प्राप्नुवन्। अनेके नक्सलवादिनः तत्र सुरक्षाबलैः मारिताः। अनेके च सुरक्षाबलानां समक्षम् आत्मसमर्पणम् अपि कृतवन्तः। एतस्मिन् संघर्षे एकः वीरः पञ्चतां गतः। केन्द्रीयगृहमन्त्रिणम् अमितशाहं समेत्य छत्तीसगढ़-राज्यस्य मुख्यमन्त्रिणा अपि सुरक्षाबलानां प्रशंसनं कृतम्। हम अपने सुरक्षा बल के जवानों के साहस को नमन करते हैं। लगातार बहुत मजबूती के साथ वो लोग लड़ाई लड़ रहे हैं। माननीय गृह मंत्री जी का भी संकल्प है कि 31 मार्च 2026 तक पूरे देश से नक्सलवाद को समाप्त करना है और उस तेजी के साथ काम भी हो रहा है और हमको पूरा भरोसा है कि माननीय गृह मंत्री जी का संकल्प पूरा होगा और हमारा जो बस्तर स्वर्ग है वहाँ भी पूरे देश दुनिया के लोग जा पाएंगे। भारत प्रशासनस्य जैव प्रविधि विभागान्तर्गतं स्थापितायाः बाइरैक अर्थात् जैव प्रविध्योद्योग अनुसन्धान सहायता परिषदः 13 स्थापनादिवसः समाचरितं गतः। एतस्मिन् अवसरे नेक्स्कार्ड-19 इत्यस्य संस्थापकः प्रोफेसर राहुल पुरवारः स्वदेशनिर्मिते CAR T सेल् थेरपी इत्येतस्मिन् विषये व्याख्यानं कृतवान्। अत्र अवसरे जैवविभागीयः सचिवः डॉक्टर राजेश गोखले वर्यः बाइरैक इत्येतस्याः परिषदः प्रशंसनं कृतवान्। असौ उक्तवान् यत् जैव प्रविधि क्षेत्रे नवाचारार्थं कर्तुं विश्वस्य अपेक्षाः भारतदेशे सन्ति। BIRAC can come up with a very progressive looking outlook of how one can really build it. The 1 lakh crore scheme that is actually being launched by Government of India, I think it's still under the process, although announced in the budget, will soon come to the light, and I think will bring in a lot of investment that needs to be deployed. BIRAC can bring in completely new model of governance of where to prioritize, which technologies to give priority on, which technologies when we want to do it will actually have faster cycle of commercialization, and how we can support. मुख्यमंत्री योगी आदित्यनाथः अद्य रामनगरं गच्छेत्। तत्र अयोध्यानगरे मुख्यमंत्री हनुमानगढ़ीति मन्दिरे दर्शनं कुर्यात्। अथ रामस्य बालस्वरूपस्य अपि दर्शनं पूजनं च कुर्यात्। अथ विभिन्नेषु कार्यक्रमेषु असौ तत्र सम्मिलितः भवेत्। अत्रान्तरे मुख्यमंत्री अयोध्यायाः विकासेन सममेव आयोजयिष्यमाणां रामनवमीम् अवलम्ब्य विधीयमाने सज्जताविषये अधिकारिभिः समं चर्चां कुर्यात्। तावत् मुख्यमंत्री योगी आदित्यनाथः तत्र राजसदने आयोज्यमानं लिटरेचर फेस्टिवल इति कार्यक्रमं समेत्य अनेकेषु अन्येषु महत्वाकांक्षी योजनापरकेषु कार्यक्रमेषु अपि सम्मिलितः स्यात्। राष्ट्रीय स्वयंसेवक संघस्य 3 दिवसीयाखिल भारतीय प्रतिनिधि सभायाः मन्त्रणा बेंगलुरु नगरे अद्य प्रभृति समाचरति। या हि खलु मार्च मासस्य 23 दिनाङ्कं यावत् आयोजयिष्यते। एतस्मिन् उपवेशने राष्ट्रीय स्वयंसेवक संघेन सम्बद्धानां 32 संघटनानाम् अध्यक्षाः महासचिवाः उपस्थास्यन्ति। अत्रान्तरे भाजपा इति दलस्य राष्ट्रीय अध्यक्षः JP नड्डाः संघटनमन्त्री BL सन्तोषः अपि उपस्थास्यतः। मन्त्रणायां सरसङ्घसञ्चालकस्य डॉक्टर मोहन भागवतस्य सम्बोधनमपि प्रकाशितं स्यात्। तदनन्तरम् अनेके प्रस्तावाः पारिताः भविष्यन्ति। सममेव संघविस्तारस्य व्यापककार्ययोजना सज्जिता भविष्यति। अथ देशसमाजेन सम्बद्धेषु विभिन्नेषु विषयेषु विचारः भविष्यति। उज्जैन स्थितिः अस्ति महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयः। भारतीय ज्ञानपरम्परायाः किं वा भारतीय संस्कृतेः संरक्षणक्रमे एषः विश्वविद्यालयः अग्रभूमिकां निभालयति। अनेन विश्वविद्यालयेन विशिष्टः कश्चन निर्णयः स्वीकृतः यत् विश्वविद्यालयस्य पत्रादिषु संकेतेषु प्रमाणपत्रेषु सर्वत्र इंडिया इति शब्दस्थाने अधुना भारत इति शब्दस्य प्रयोगः भवेत्। विश्वविद्यालयस्य कार्यपरिषदः उपवेशने एषः निर्णयः स्वीकृतं गतः।
एतादृशः निर्णयकर्ता अयं मध्यप्रदेशस्य प्रथमः विश्वविद्यालयः संवृत्तः। विश्वविद्यालयस्य कुलपतिः एतं विषयं सगौरवं विज्ञापितवान्। संस्कृतविश्वविद्यालये संस्कृतेः रक्षणं भवतु, भारतीयतायाः रक्षणं भवतु इति कृत्वा एक उपक्रमरूपेण विश्वविद्यालयस्य सर्वविवरणेषु सर्वत्र विश्वविद्यालयस्य रेकार्ड् इत्यादिषु सर्वत्र इण्डिया इत्यस्य स्थाने भारतम् इति शब्दस्य प्रयोगः भवेत् इति एकः प्रस्तावः तत्र आनीतः। सर्वसम्मत्या अङ्गीकृतं। तेन अभूतपूर्वः कश्चन निर्णयः उज्जयिनीस्थ महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयद्वारा कृतः। एषः निर्णयः इतरेषां कृतेपि कदाचित् मार्गदर्शकं भवेत् इति भावयामि। संयुक्त राज्य अमेरिकादेशे इलान् मस्क् इत्येतस्मै विभागीयः निर्देशः ख्यापितं गतः। न्यायालयेन विवरणादिकं प्रसारयितुम् अवरोधः कृतः अस्ति। अथ कथितं यत् नामादीनाम् अन्वीक्षणक्रमे लोकानां गोपनीयसूचनानां प्रसारणं कथमपि न स्वीकार्यम् इति। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड् ट्रम्प् इत्येषः संयुक्तराज्यामेरिकादेशे शिक्षाविभागं पिधातुं कार्यातुरः दृष्टिं गतः। एतत् सम्बद्धे एकस्मिन् कार्यकार्यादेशे असौ हस्ताक्षरमपि कृतवान्। संघीय शिक्षा विभागस्य पिधानसम्बद्धेषु पत्रेषु हस्ताक्षरकारणात् पूर्वं ट्रम्प् इत्येषः एकं विद्यालयं प्राप्तवान्। तत्र सौ उक्तवान् यत् पूर्वराष्ट्रपतिः जिमी कार्टर् इत्येषः एतं संघीय शिक्षा विभागं निर्मितवान् आसीत्। तदा तदीयमन्त्रिमण्डलसदस्यैः अपि एतस्य विरोधः कृतः आसीत्। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।